ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिगन्तोष्टूयमानोऽप्यगुणोऽपि भुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणस्य चतुर्थं पादं पठन्तः स्मः। पादस्यास्य पञ्चमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र सर्वादौ अस्माभिः सूत्रं पठितम् अब्दादयश्च इति। तत्र अब्दादिगणे पठिताः शब्दाः दप्रत्ययान्ताः निपात्यन्ते इति तत्र सूत्रस्य अर्थः पठितः। अवति इति अब्दः, कुन्दः इति उदाहरणद्वयं पठितं। तत्र कौतेर्नुं च इति गणसूत्रद्वारा अस्य उदाहरणस्य सिद्धिः कृता। ततः परं तत्र वलिमलितनिभ्यः कयन् इति अग्रिमं सूत्रं पठितम्। वल्यादिभ्यः धातुभ्यः कयन् इति प्रत्ययः भवति इति अर्थः दृष्टः। ततश्च वलयं मलयः तनयः इत्यादीनि उदाहरणानि साधितानि। तदनन्तरं वृह्रोः शुब्दुकौ च इति अग्रिमं सूत्रं पठितं। वृह्र आभ्यां धातुभ्यां कयन् इति प्रत्ययः भवति, अपि च धात्वोः यथासङ्ख्यं शुगागमः दुगागमश्च भवति इति अर्थः दृष्टः। वृषयः आश्रयः इति एकम् उदाहरणं, वृषय इति हृदयम् इति च उदाहरणान्तरं तत्र दृष्टम्। ततः मिपिभ्यां रुः इति अग्रिमं सूत्रं पठितं। मी अपि च पि आभ्यां रु इति प्रत्ययः भवति। मेरुः पेरुः इति उदाहरणद्वयं साधितं। ततः बाहुलकात् पिबतेरपि इति तत्र पठितम्। अतः पारुः संवत्सरवपुः पारुः इति भवति इति तत्र उक्तम्। ततः जत्र्वादयश्च इति सूत्रं पठितं। जत्रु अश्रु इत्यादयः शब्दाः अत्र निपात्यन्ते रुप्रत्ययान्ताः। ततः रुषादिभ्यां कृन् इति सूत्रं पठितं। रुधातोः शद इति ण्यन्ताच्च कृन् इति प्रत्ययः भवति। उदाहरणं रुरुः इति साधितं। शत्रुः इति चापि साधितं। शत्रुः इत्यत्र प्रज्ञादौ पाठात् ह्रस्वत्वं भवति इति च तत्र ग्रन्थे पठितं। तदनन्तरं जनिदाच्युसृवृमदि शमिनमिभ्रीम्भ्य इत्त्वन्त्वन्। ततः कथम् इत्त्वन्त्वन् निन् शक् स्य ढ डटाटचः अर्थात् तद् इत्त्वन् त्वन् त्नण् क्विन् शक्स्य ढ डट अटच् एते प्रत्ययाः जन्यादिभ्यः क्रमशः पठिताः। तत्र जनित्वौ दात्वः चौत्नः। ततः तदनन्तरम् अङ्कुशः सृणिरङ्कुशश्चन्द्रः। सूर्यः वायुश्च वृषः आर्द्रकं मूलकं च मत्स्यः षण्ढः नटः भरतः इत्यादीनि उदाहरणानि अत्र क्रमशः इत्त्वनादिषु प्रत्ययेषु कृतेषु दृष्टानि। तदनन्तरं सूत्रं पठितम् अन्येभ्यो दृश्यन्ते इति। एते इत्त्वनादयः अन्येभ्यः अपि दृश्यन्ते। पेत्वं भृशम् इति उदाहरणद्वयं तत्र साधितं। ततः
कुसेरुम्भो मेदेताः इति अग्रिमं सूत्रं पठितम्। तत्र कुसधातोः उम्भ, उम, ईद, इत एते प्रत्ययाः भवन्ति। कुसुम्भं, कुसुमं, कुसीदं, कुसितः इत्यादयः तत्र प्रयोगाः दृष्टाः। तदनन्तरं सासनि सानसि वर्णसि पर्णसि तण्डुलाङ्कुश चषालेल्वलपल्वलधिषणशल्याः इति सूत्रं पठितम्। एतेन सूत्रेण सानसि इत्यादयः शब्दाः निपातिताः। अत्र निपातनप्रकारः अर्थः च अस्माभिः सूत्रे दृष्टः, नाम व्याख्याया मूले दृष्टः। तदनन्तरं मूषक्यबिभ्यः क्लः इति अग्रिमं सूत्रं पठितं। मूषक्यबिभ्यः एवं मूषक् अब् एभ्यः धातुभ्यः क्ल इति प्रत्ययः भवति। मूलं शक्लः, अम्ब्लः, अम्लः इति अमेः अपि बाहुलकात् भवति इति उक्तम्। इमानि उदाहरणानि तत्र दृष्टानि। ततः माछाससिभ्यो यः इति अग्रिमं सूत्रं पठितम्। मादिभ्यः धातुभ्यः तत्र य इति प्रत्ययः भवति। माया, छाया, सस्यं, बाहुलकात् सुनोतेः, सव्यं दक्षिणवामयोः इति तत्र उदाहरणान्तरं च दृष्टम्। ततः जनेर्यक् इति अग्रिमं सूत्रं पठितम्। ततः जनधातोः यक् इति प्रत्ययः भवति। ये विभाषा आत्वविकल्पः स्मारितः। जन्यं युद्धं, जाया, भार्या इति आत्वविकल्पद्वारा अर्थभेदोऽपि भवति इति उदाहरणे दृष्टम्। ततः अज्ञादयश्च इति अग्रिमं सूत्रं पठितम्। अज्ञादिगणे पठिताः शब्दाः ये वर्तन्ते ते अत्र निपात्यन्ते इति तत्र उक्तं। यदन्ताः निपात्यन्ते इत्युक्तम्। अग्न्यः, कन्या, वन्ध्या इति एते शब्दाः साधिताः। एतेषु निपातनप्रकारः अपि दृष्टः। ततः स्नामदिपद्यर्तिप्रूषकिभ्यः वनिप्रत्ययविधायकमिदं सूत्रं पठितं। स्ना इति इत्यादिभ्यः धातुभ्यः वनिप् इति भवति। तत्र स्नावा अर्थात् रसिकः, मद्वा अर्थात् शिवः, पद्वा अर्थात् पन्थाः, अर्वा अर्थात् तुरङ्गगर्ह्यः च, तुरङ्गगर्ह्ययोः इत्युक्तं। पर्वा ग्रन्थिः, प्रस्तावश्च, शक्वा हस्ती, ईभ्रौ नाम तत्र वनोरज इत्यनेन पक्षे शक्वरी अङ्गुलिः इत्यपि भवति इति तत्र पठितम्। ततः गतपाठस्य अन्ते सूत्रं पठितं। शीं कृषि रुहि जिक्षि सृघृभ्यः कुनिप्। शीङादयः एते धातवः, एतेभ्यः कुनिप् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। शीवा अजगरः, कृष्वा सृगालः, रुह्वा वृक्षः, जित्वा जेता, क्षित्वा वायुः, सृत्वा प्रजापतिः, धृत्वा विष्णुः इति इमानि उदाहरणानि अत्र क्वनिप्रत्ययान्तानि गते पाठे साधितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। स्नावेति उपधादीर्घनलोपादि अर्वेति ऋधातोर्वनिपि गुणः वजिवाहार्वगन्धर्व हयसैन्धवसप्तयः इत्यमरः ञीब्राविति वनोरचेत्या इत्यनेनेत्यादिः शीं कुशिरुहि शीं स्वप्ने कृश आह्वाने रुहबीजजन्मनि जिजये क्षिनिवासगत्योः सृगतौ धृधारणे एभ्यः क्वनिप् स्यात् जित्वेति क्वनिपः पित्वात् ह्रस्वस्य पिति कृतीति तुकु एवं क्षिप्त्वा सृत्वेत्यादि इति
एतावत्पर्यन्तः व्याख्याभागः च गते पाठे पठितः। अयम् अस्मत्क्रमे पञ्चमः पाठः उणादिप्रकरणस्य चतुर्थस्य पादस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य चतुर्थपादस्यास्य षष्ठः पाठः तत्र आरब्धः भवति। तत्र अग्रिमं सूत्रं भवति ध्याप्योः सम्प्रसारणं च इति। तत्र ध्याप्योः इति षष्ठ्यन्तं भवति। सम्प्रसारणमिति प्रथमान्तं च इति अव्ययपदं भवति। शीं कृषि रुहि क्षीसृदृभ्यः क्वनिप् इत्यतः क्वनिप् इत्यनुवर्तते। ध्याश्च प्याश्च ध्याप्यौ तयोः ध्याप्योः इति इतरेतरयोगद्वन्द्वः अत्र द्रष्टव्यः। व्याख्याता सूत्रार्थं कथयति। ध्यै चिन्तायां, चिन्तायम् इति जातमस्ति मम पुस्तके, तत्र या इति कर्तव्यः। अस्तु, ध्यै चिन्तायां प्यञ् वृद्धौ आभ्यां क्वनिप् स्यात् सम्प्रसारणं चेत्यर्थः। सम्यक्। तर्हि धीवा कर्मकरः, तर्हि ध्यै क्वनिप्, क्वनिपः वन् अवशिष्यते। ध्यै वन् सम्प्रसारणं यकारस्य इकारे, तदेव कथ्यते। यकारस्य इकारे हलः इति दीर्घः, नाम यकारस्य इकारः भवति। सम्प्रसारणाच्च इत्यनेन पूर्वरूपमपि अत्र द्रष्टव्यं। तर्हि किं जायते? झि इति जायते खलु। यथा ऐकारस्य यकारस्य स्थाने इकारः, एवं खलु। का स्थितिः जाता? ध इ ऐ सम्प्रसारणाच्च पूर्वरूपं। ध इ धि वन् हल हलः इति दीर्घः, हल इत्यनेन सूत्रेण दीर्घे सति धी वन् इति शब्दः अत्र सिद्धः भवति। विभक्तिकार्ये कृते धीवा इति रूपं सिद्धं भवति। सम्यक्। ततः प्यञ् वृद्धौ इति यः धातुः, तस्मात् प्यै इत्येतस्मात् तत्र क्वनिप् इति प्रत्ययः भवति। अत्रापि तदेव सम्प्रसारणप्रकारः पूर्वदेव अस्ति। यथा ध्यै इत्यत्र कृतः तावदेव पूर्वरूपम् इत्यादिकं कृत्वा हलः इत्यनेन दीर्घे च सति पीवन् इति रूपं तत्र सिद्धं भवति। पीवा पीवानो पीवानः, एवं खलु। कोऽर्थः? स्थूलः। अतः अपि च धीवा धीवानो धीवानः, तस्य तु अर्थः कर्मकरः इति उक्तः एव। स्थूलः इत्यपि मूले उक्तमेव। एवं किल। ततः अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं दृश्यते मूले व्याख्यायां च अदेर्धच इति इत्यस्ति। अदेः इति पञ्चम्यन्तं भवति पदं। धः इति लुप्तप्रथमाकं ध इति, च इति अव्ययं भवति। शीं कृषि इत्यादिसूत्रात् क्वनिप् इति अनुवर्तते। सूत्रार्थः व्याख्यात्रा उच्यते। अदभक्षणे अस्मात् क्वनिप् धकारश्चान्तादेश इत्यर्थः। सम्यक्। तर्हि अध् वन्, नाम अद् वन् इति भवति। धकारान्तादेशे सति अध् वन् अध्वन् इति रूपं सिद्धं भवति। विभक्तिकार्ये कृते अध्वा अध्वानौ अध्वानः इति रूपं भवति। सम्यक्। मार्गः इति अर्थः प्रसिद्धः अस्ति एव। अग्रिमं सूत्रं पश्यामः। प्र ईरषदोस्तुट् च इति अस्ति मूले व्याख्यायां च सूत्रम्। तत्र वस्तुतः प्रथमं पदं प्रे इति भवति। शाकल्यलोपव्यवस्थया तत्र एकारश्रवणं न जायमानम् अस्ति।
प्रेति सप्तम्यन्तं भवति। ततः ईरशदोः, ईरश्च शत् च, ईरशदोः नाम इतिरेतरयोगद्वन्द्वो भवति, षष्ठी अत्र भवति, पञ्चम्यर्थे एषा षष्ठी भवति। तुट् इति प्रथमान्तं च इति अव्ययं शीं कृषि इत्यादिसूत्रात् क्वनिप् इत्यनुवर्तते। अतः सूत्रार्थः उच्यते ईरगतौ शद्लशातने आभ्यां प्रे उपपदे क्वनिप् स्यात् तस्य तुडागमश्च। क्वनिपः तुडागमः टित्वात् तस्य आद्यावयवत्वेन आगत्य तिष्ठति। प्रेर्त्वा एवं खलु। प्रशस्त्वा च सागरः। तर्हि कः धातुः ईर्, ईर् वन् तस्य तुडागमः प्र ईर् त्वन् एवं खलु। ईर्त्वन् प्र ईर्त्व व्याख्यातः प्र ईर्त्वेति स्थिते गुणः प्रेर्त्वन् इति मूलशब्दः अत्र सिद्धः भवति। प्रेर्त्वा प्रेर्त्वानो प्रेर्त्वानः एवं शद् शातने इति खलु। तत्र खरिच इत्यनेन नाम तुडागमः प्रत्ययसे भवति खलु, खरिच इत्यनेन दकारस्य तकारः। अतः प्रशत्वा च सागरः। समुद्रस्य कृते व्यवह्रियमाणम् इदं शब्दद्वयं। व्याख्याता कथयति प्रेर्त्वरीति मूले उक्तं खलु, प्रेर्त्वरी प्रशस्त्वरी च नदी। ओह्, तद्नद्याः कृते उच्यते। कथयति व्याख्याता वनोरचयति ङीप् रश्चान्तादेशः एवं प्रशस्त्वरी मूले अपि दत्तमस्ति खलु प्रशस्त्वरी इति च रूपं सिद्धं भवति। तर्हि प्रेर्त्वा प्रेर्त्वानौ प्रेर्त्वानः, प्रशस्त्वा प्रशस्त्वानौ प्रशस्त्वानः, प्रेर्त्वरी प्रेर्त्वर्यौ प्रेर्त्वर्यः इति नदीशब्दवत् रूपाणि प्रशस्त्वरी इत्येतस्यापि। तर्हि समुद्रस्य नद्याः च कृते व्यवह्रियमाणं शब्दद्वयम् अस्माभिः नूतनतया ज्ञातम् अत्र। अग्रे सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते सर्वधातुभ्य इन् इति। तत्र सर्वे च एते धातवश्च सर्वधातवः। तेभ्यः सर्वधातुभ्यः पञ्चमी बहुवचनान्तं भवति। इन् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। एवं ततः सूत्रार्थः सरलः। व्याख्याता कथयन्नस्ति सर्वेभ्यः धातुभ्यः इन् प्रत्ययः इत्यर्थः। कस्मिन् अर्थे अर्थं वयं जानीमः। कर्तरि कृत् बाहुलकात् क्वचित् भिन्ना व्यवस्था द्रष्टव्या भवति। अस्तु, तर्हि तत्र उदाहरणानि पश्यामः। पचिरग्निः, पच धातोः इन् इति प्रत्ययः। पचति इति पचिः, पचति इति पचः अपि भवति, पचिः इत्यपि भवति, परन्तु अग्नेः अपि नाम इदं भवति। एवं खलु। डुपचष्पाके इति किल। तुडति इति तुडिः, तुड त्रोटने अर्थे अस्ति खलु धातु। तुड तोडने वा त्रोटने वा इति स्मरामि। त्रोटनं स्मरामि, द्रष्टव्यं तोडनम् इति स्यात् वा इति। ततः एकः इदित् अस्ति धातुः तुडि तोडने, तस्य नुमागमः भवति। अतः तुण्डिः। ततः वलसंवरणे इति धातुः पठितः। वलिः इन् प्रत्ययः। ततः वटति संवृणोति इति वलिः इति। एवं खलु। अग्रे वटिः इति अस्ति खलु। वटवेष्टने इन् प्रत्यये सति वटिः इति सिद्ध्यति। ततः
यज एवं खलु अस्मात् इनि प्रत्यय यजिः यजमानार्थः भवति। ततः देव इति उपपदात् यज धातोः इनि देवयजिः इत्यपि दृश्यते, नाम उपपदपूर्वकतया अपि दृश्यते। देवान् यजति इति देवयजिः। काशते इति काशिः, सम्यक्। काशृदीप्तौ इति धातोः इन् प्रत्यये सति इनः इ इति अवशिष्यते, काशिः इति, सम्यक्। तत्र व्याख्याता किं कथयन्नस्ति, शचिरिति। क्वास्ति मूले शचिः? मूले शचिः तु न क्वापि दृश्यते। अग्रे कथयति डुपचष्पाके अस्माद्दिनिरिति। तर्हि शच् इति लेखनदोषः जातः वर्तते। किं कर्तव्यं तर्हि? तत्र ष इत्येतस्य स्थाने प इति कर्तव्यः, सम्यक्। अस्तु, अग्रे पठामः। व्याख्यातरमादौ डुपचष्पाके अस्मादिनि प्रत्ययः ननु कोटिरित्य अस्तु कोटि इत्यत्र अग्रे आगमिष्यति विचारः, तत्रैव पठामः। अस्माभिः क्व यावत् पठितं? काशते इति काशिः, सम्यक्। यतते इति यतिः, संन्यासी, मोक्षादिनिमित्तं यतते। ततः यति प्रयत्ने इति धातुः भवति खलु, यतिः इत्यत्र। अस्तु, ततः मल्लधारणे इति धातुः अस्ति, इनि प्रत्यये मल्लिः, मल्ली। तत्र कृतिकारादक्तिनः इत्यनेन नी प्रत्ययः द्रष्टव्यः, सम्यक्। केलृचलने इत्यस्मात् इनि केलिः, क्रीडा इत्यर्थो भवति। मसी परिणामे अस्मात् इनि मसिः इति भवति। अग्रे कथयति व्याख्याता ननु कोटिरित्यत्र गाङ्गुटादिभ्यो ण्यणिते इति इन् प्रत्ययस्य ङित्वात् कथं गुणः इत्यत्र आह बाहुलकादिति। मूले बाहुलकादगुणः कुटधातोः, एवं खलु। अतः कोटिः इति तत्र सिद्ध्यति, एवं खलु। हेलिः इत्यस्ति अग्रे। हिलभावकरणे हेलिः अवहेलन इति अर्थः भवति खलु। प्रहेलिका इत्यपि अर्थः भवति। ततः बोधिः, बुध अवबोधने इति धातोः तत्र गुणः च भवति, लघुपदगुणः च भवति। बोधिः इन् प्रत्ययान्तः अयमपि शब्दः। तु नदी, नदी समृद्ध्यर्थकः यः धातुः नुं भवति, नन्द इ नन्दिः, एवं खलु। कलिः कलशब्दसंख्यानयोः, एवं खलु। इन् प्रत्यये सति कलिः इति, कलहः इति अपि अर्थः भवति। कालविशेषस्यापि नाम भवति, कलियुगम् इति। एते शब्दाः अत्र भवन्ति। अत्र तु कतिपयानि एव उदाहरणानि दत्तानि सन्ति, अन्यानि अपि उदाहरणानि अत्र सम्भवन्ति। स्वामी दयानन्दसरस्वतीमहोदयः तत्र विपणि, धडि, घटि, वलि, मणि, तडि, कटि इत्यादीन् अन्यान् अपि शब्दान् साधयति, एवं खलु। यथा उणादयो बहुलम् इति अग्रे पठिष्यते। पूर्वमपि सिद्धान्तः पठितः वर्तते, कृतो बहुलम् इति, एवं किल। ततः अग्रिमं सूत्रमधुना पश्यामः। हृपिषि रुहि वृति, मूले समग्रं सूत्रमेवं भवति। हृपिषि रुहि वृति विधि छिदि कीर्तिभ्यश्च इत्यस्ति। तत्र सूत्रे हृपिषि रुहि वृति विधि छिदि कीर्तिभ्यः इति पञ्चम्यन्तं प्रथमं पदं भवति।
च इति अव्ययपदं भवति। सर्वधातुभ्य इन् इत्यतः इन् इति अनुवर्तते। तत्र व्याख्याता सूत्रार्थं कथयति। ह्रियहरणे पिश्ल संचूर्णे रुह बीजजन्मनि वृतुवर्तने विदज्ञाने छिदिर द्वैधीकरणे कृत संशब्दने एभ्यः इन् प्रत्यय प्रायः 7 वर्तन्ते। एभ्यः इन् प्रत्ययः इत्यर्थः। अग्रे च कथयति व्याख्याता पूर्वसूत्रेणैव सिद्धे इदं वचनम् अच इह अच इहि इगुपधादिति कप्रत्ययः एतदुभयबाधनार्थम् इगुपदज्ञा प्रीकिरः कः इत्यस्ति खलु। अच इहि एवं खलु, तस्य च बाधनाय इदं सूत्रं भवति। नाम अत्र अजन्ताः अपि केचन वर्तन्ते, इगुपधः अपि वर्तन्ते। अतः इप्रत्ययः वा कप्रत्ययः वा अत्र नापेक्षितः, इन् इत्येव अपेक्षितः। तदर्थं सूत्रारम्भः अयं। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। अतः अयं नियमः अस्ति इति सूत्रस्य प्रयोजनम् अस्ति। सम्यक्। उदाहरणानि साधयामः। प्रथमम् उदाहरणं हरिः। हृ इति धातुः खलु प्रथमः, अतः तत् साध्यते। हरिः इनि गुणः, नाम गुणः भवति। हरिर्विष्णावः विन्द्रे भेके सिंहे हये रवौ, नाम एषु अर्थेषु हरिशब्दः भवति इति भावः। व्याख्याता कथयति यमानिलेन्द्रचन्द्रार्कविष्णुसिंहाशु वाजिषु शुका हि कपिभेकेषु हरिर्न कपिले त्रिषु इत्यमरः। एवं खलु, एतावन्तः अर्थाः भवन्ति हरिशब्दस्य। एवं खलु। अचः अत्र अच इः प्राप्तः, नाम इ प्रत्ययः प्राप्तः, सः न भवेत्। यतः नित्स्वरः अपेक्षितः इति कृत्वा इन् इत्येव अत्र भवतु इत्यर्थम् अत्र सूत्रारम्भः यः कृतः तत्र हृ इति धातुः पठितः इति भावः। सम्यक्। ततः अग्रे पठामः। अग्रिमः धातुः भवति पिषधातुः। पेशिरिति व्याख्याता कथयति। मूले उक्तं खलु पेशिर्वज्रं कथयति। इगुपदात् कः प्राप्तः, नाम कप्रत्ययः प्राप्तः, सः नापेक्षितः। सम्यक्। इति वस्तुतः तत् सूत्रं किम्, अष्टाध्यायीस्थम्। अतः अष्टाध्यायी आदौ वा गुणादिकोशः आदौ वा इति चेत् तत्र इगुपदात् कप्रत्ययविधानं कदाचित् शाकटायनव्याकरणे अन्यत्रापि स्यात् इति समन्वयनं कर्तव्यं। यदि शाकटायनप्रणीतानि इमानि सूत्राणि इति पक्षः स्वीक्रियते तर्हि समीचीनं। ततः अस्तु अग्रे कथयति इगुपधात् कित्। अस्तु नैव तत्तु अग्रिमं सूत्रमस्ति। अग्रिमानि उदाहरणानि व्याख्यात्रा नोच्यमानानि सन्ति, वयं पश्यामः। अग्रे धातुः वर्तते रुह। बीजजन्मनि इति भवति खलु धातुः। तर्हि रुह धातोः इनि रोहि पुगन्तलघुपदगुणः भवति। रोहिर्व्रती इति भवति। ततः अग्रे धातुः भवति वृत्। लघुपदगुणः भवति वर्तिः। एवं खलु, वर्तिका भवति खलु, दीपादिकं ज्वाल्यते यया। ततः विद् धातोः विदसत्तायाम् अथवा अन्योपि यत्र गृहीतुं शक्यः। विधि इति उक्तं खलु, प्रायः अन्यः न ग्रहीतुं शक्यः, सत्तार्थकः एव ग्राह्यः। अथवा सामान्येन इकारनिर्देशश्चेत् तर्हि तु यः कोऽपि गृहीतुं शक्यः। तथैव अस्ति। अस्तु, तर्हि लघुपदगुणः भवति वेदिः इति साध्यते। यज्ञभूमिः अथवा पूजास्थानविशेषः। ततः अग्रे भवति छिदधातोः इनि छेदिः। कोऽर्थः, छेत्ता इति उक्तं मूले। अन्तिमः धातुः दृश्यते छिदि कीर्ति
अर्थात् तद् कृतसंशप्तने इका निर्दिष्टः वर्तते धातुः मूले। अतः कृत इ एवं खलु। प्रकृते ऋत इद्धातोः इत्यनेन इदादेशः ऋवर्णस्य स्थाने भवति, स च रपरसन् प्रवर्तते। अतः कीर्ति विभक्तिकार्ये कृते कीर्तिः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रिमं सूत्रम् अधुना पठामः। इगुपधात् कित् इति श्रूयते मूले व्याख्यायां च सूत्रं। सर्वधातुभ्यः इन् इति इन् इत्यनुवर्तते। सम्यक्। तत्र व्याख्याता अपि कथयति इन् इत्यनुवर्तते। इग् उपधः यस्य सः इगुपधः तस्मात् इगुपधात्। सम्यक्। व्याख्याता कथयति अन्येभ्योऽपि इगुपधेभ्यः धातुभ्यः इन् प्रत्ययः स्यात्, स च किदित्यर्थः। पूर्वसूत्रे पिषादीनां ग्रहणं कित्वा भावार्थम् अत एव पेषिरिति गुणः सिद्ध्यति। सम्यक् इति भावः। एतान् विहाय अन्यत्र इन् कित् भवति, तस्य फलं तु गुणाभावः। तदेव कथयति कृषिरिति कित्वान्न गुणः। सम्यक्। कृषधातुः विलेखनार्थे इगुपदः अस्ति एव न वा। ततः तदेव कथयति कृषविलेखने धातुः अस्तु। ऋषिः न वा, ऋषीगतौ। तर्हि ऋष इति धातोः इनि लघुपदगुणः न भवति। ऋषि विभक्तिकार्ये कृते ऋषिः इति सिद्ध्यति। एवं खलु। ततः अग्रे भवति शुचिः। एवं खलु। शुचधातोः इनि गुणः न भवति। शुचिः तत्र ई शुचिर्पूती भावे इति धातुः भवति खलु। अग्रे लिपिः, लिप उपदेः। अतः लिपधातोः इनि लिपिः लघुपदगुणः न भवति। अग्रे कथयति बाहुलकात् बत्वे लिबिः, लिबिः इत्यपि उच्यते। तत्र बत्वं भवति। ततः अग्रे कथयति तूलनिष्कर्षे नाम धातुः, तस्मात् इनि तूलिः कार्पासविशेषः भवति खलु। नैव, अन्यार्थः अस्य अस्ति, तद् लेखनीविशेषः। अस्तु। तूली कूचिका नाम कृतिकारादत्तिनः इत्यनेन ङीषि तूली इत्यपि भवति इति भावः। एवम् अन्येपि एतादृशाः इगुपदाः ये वर्तन्ते धातवः, ये गते सूत्रेण परिगणिताः, तेभ्यः विहितः यः इन्सः किज्ञेयः। समीचीनं। ततः अग्रिमं सूत्रं पठामः। भ्रमेः सम्प्रसारणं च इत्यस्ति। भ्रमेः इति पञ्चम्यन्तं, सम्प्रसारणमिति प्रथमान्तं, च इति च अव्ययं भवति। सर्वधातुभ्यः इन् इत्यतः इन् इत्यनुवर्तते। सूत्रार्थं कथयति व्याख्याता भ्रमु अनवस्थाने अस्मादिन् स्यात्, सः च कित् सम्प्रसारणं चेत्यर्थः। एवं खलु। सः च कित् भवति, अपि च सम्प्रसारणं च भवति। कस्य? धातोः इति भावः। तत्र रेफः अस्ति खलु, तस्य सम्प्रसारणं भवति। अतः भ्रम इन्, भ्रम इ सम्प्रसारणं पूर्वरूपं ऋवर्णः आगच्छति। भ्रम इ भ्रमि। एवं खलु। कित्वात् सम्प्रसारणात् परं लघुपदगुणः न भवति। भ्रिमिः इति सिद्ध्यति। वातः, भ्रिमिर्वातः, वायोः नामान्तरं भवति। तदेव व्याख्याता कथयति भ्रिमिरिति कित्वान्न गुणः। सम्यक्। अग्रे कथयति ननु भ्रमिरिति
ननु कथं भ्रमिरित्यतः बाहुलकादिति मूले पश्यन्तु। बाहुलकाद् भ्रमिः नाम बाहुलकात् सम्प्रसारणादिकं नापि भवति, अतः भ्रमिः इत्यपि रूपं भवति इति भावः। वातः इति अर्थे एव स्यात् इति चिन्तयामः। अस्तु, अर्थान्तरं चेत् स्यात् तर्हि एकवारं कोशः द्रष्टव्यः। ततः तत्र अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च अग्रे सूत्रं दृश्यते। क्रमितमिषति स्तम्भामत इच्च। क्रमितमिषति स्तम्भामत इच्च। अस्तु, तत्र पदच्छेदमादौ पश्यामः। क्रमितमिषति स्तम्भाम् इति प्रथमं पदमत्र षष्ठी बहुवचनान्तं वर्तते। क्रम्यादीनाम् इतरेतरयोगदोन्तः। अतः इति षष्ठ्यन्तम् इति प्रथमान्तं च इति अव्ययपदं भवति। सर्वधातुभ्यः इन् इत्यतः इन् इति अनुवर्तते। सूत्रार्थं कथयति व्याख्यातः। क्रमुपादविक्षेपे तमुकाङ्क्षायां शतिः स्तम्भश्च सौत्रः नाम एतद्धातुद्वयं सौत्रम् एभ्यः इन् स्यात् स च कित् इति खलु कथयति। येषाम् अकारस्य इकारादेशश्च इत्यस्ति। तर्हि एकमेकं स्वीकृत्य रूपाणि साधयामः। क्रमधातुः अस्ति पादविक्षेपार्थकः। क्रमधातोः इन् सः कित् भवति। अपि च क्रम इत्यत्र यः अकारः तस्य इत्वं भवति। क्रिम इ क्रिमि एवं खलु इति सिद्ध्यति। तदेव अत्वे इत्वे रूपम् इति कथयति। व्याख्यातः कथयति कमिरित्यर्थमाह सम्प्रसारणमित्यनुवृत्तेरिति। सम्प्रसारणमित्यनुवृत्तेः क्रिमिरपि इति एवं खलु। तर्हि एकस्मिन् पक्षे सम्प्रसारणमपि भवति इति भावः। विकल्पेन सम्प्रसारणमिदं तद् व्याख्यातः कथयति। सम्प्रसारणे त्वे नाम सम्प्रसारणं च इत्वं च पर्यायेण भवतः। सम्प्रसारणपक्षे इत्वस्य फलाभावात् सम्प्रसारणात् चेति पूर्वरूपे विशेषाभावात्। अतः विकल्पः ज्ञेयः। नाम इत्वपक्षे सम्प्रसारणं न सम्प्रसारणपक्षे इत्वन्न इति युक्त्या अत्र उभयोः प्रवृत्तिः पाक्षिकी तत्र उपपाद्यते एवं खलु। तर्हि क्रिमिः नाम सम्प्रसारणपक्षे क्रिमिः इत्यपि सिद्धं। कीटः इत्यर्थः। ततः अग्रे कः तमुकाङ्क्षायाम् इति धातोः इन् स च कित् भवति। अकारस्य इकारश्च। तिमिर्मत्स्यभेदः तद्धितेषु पठितं। तिमिः तिमिङ्गः तिमिङ्गिलः इत्यादीनि तत्र रूपाणि पठितानि इति स्मरामि। तिमिः मत्स्यभेदः भवति। ततः शतिः इति सौत्रः धातुः इत्युक्तं खलु। तत्र शितिः इन् प्रत्ययः भवति। अकारस्य इत्वं भवति। शितिः मेचकशुक्तयोः इत्युच्यते। मेचक अपि च शुक्लयोः क्षन्तव्यं। शुक्लयोः शुक्लार्थे मेचकार्थे च इदं प्रयुज्यते। स्तम्भ इति सौत्रः धातुः इति उक्तं खलु। अतः स्तिम्भिः समुद्रः। समुद्रस्य नामान्तरं भवति स्तिम्भिः इति। समीचीनं। ततः अग्रिमं सूत्रमत्र पठामः। सूत्रं भवति मूले व्याख्यायां च मनेरुच्चा। तत्र मनेः इति पञ्चम्यन्तं भवति। उत् इति प्रथमान्तं भवति। च इति अव्ययपदं भवति।
सर्वधातुभ्यः इन् इत्यतः इन् इत्येन वर्तते। सूत्रार्थः व्याख्यात्र उच्यते मनज्ञाने अस्मादिन् प्रत्ययः अकारस्य उकारश्च इत्यर्थः। सम्यक्। तर्हि मन इन् मन इ मकारोत्तरवर्तिनः अकारस्य उत्तम मुन् इ मुनि विभक्तिकार्ये कृते मुनिः व्याख्याता कृते कित्वान् न गुणः उत्वविधानानन्तरं प्राप्तः लघूपदगुणः न भवति इति भावः। एवं खलु। वाचञ्यमो मुनिः इत्यमरः इति उच्यते। अस्तु, अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। वर्णेर्बलिश्चाहिरण्ये इत्यस्ति। तत्र वर्णेः इति पञ्चम्यन्तं भवति। बलिः इति प्रथमान्तं, च इति अव्ययम्, अहिरण्ये इति सप्तम्यन्तं पदं भवति। व्याख्याता कथयति सूत्रार्थः। वर्णधातोः धातुपाठे अदर्शनादाः वर्णिः सौत्र इति वर्णौ उक् इति इत्यादिषु सूत्रेषु पठ्यते, परन्तु तत्र तु वर्णः इति शब्दः पठितः। तर्हि प्रकृते एव सूत्रे पाठसामर्थ्यात् सौत्रत्वम् अस्य धातोः ग्राह्यम्। अस्तु, सूत्रार्थं कथयति। अस्मादिन् स्यात्, नाम सौत्रः यः वर्णधातुः तस्माद् इन् स्यात्। अहिरण्ये अभिधेये, नाम हिरण्यार्थः न गम्यमानः भवेत्। अहिरण्ये अभिधेये बलिरादेशश्च इत्यर्थः। धातोः बलिः इति आदेशः भवति। अस्य बलिरादेशः मूले उक्तं खलु। तत्र उदाह्रियते। करोपहारयोः पुंसि बलिः प्राण्यङ्गके स्त्रियाम् इति अस्ति। एवं खलु इति भवति विशेषते। वर्ण इन् धातोः स्थाने बलि इति आदेशः। बल् इन् बलि इति अस्ति। अहिरण्ये गम्यमाने इदं वर्तते। अग्रे कथयति। वबयोरैक्यात् वलिः, नाम वलिः अपि भवति, नाम बबयोः अथवा वबयोः अभेदः स्वीक्रियते भागुर्यादिभिः। तद् लक्ष्यानुरोधेन स्वीक्रियते अस्माभिरपि। एवं खलु। हिरण्ये तु वर्णिः सुवर्णं, तत्र अयं बलिः इति आदेशः न भवति। एवं खलु। अतः तत्र तु वर्णधातोः इन् इति तथैव वर्णिः इति रूपं सिद्धं भवति इति भावः। बलिः कश्चन दैत्यविशेषः आसीत्। एवं खलु। वर्णिः इत्यपि साधितम्। अस्तु, हिरण्ये तु वर्णिः सुवर्णम् इति अर्थः उक्तः। अस्तु, भवतु। नाम अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति। वसि वपि यजिराजि, मूले समग्रं सूत्रं यदि पश्यामः तर्हि वसि वपि यजिराजि व्रजि सदि दहि वाशि वादिवारिभ्य इञ इति भवति अग्रिमं सूत्रं। तस्य प्रथमं पदं वसि वपि इत्यादि यद् वर्तते तत्र पञ्चमी विभक्तेः बहुवचनं भवति। इतरेतर योगद्वन्द्वः च अत्र समासः भवति। विभज्य अर्थनिर्देशपूर्वं व्याख्यात्र वक्ष्यते। इञ इति प्रथमान्तं भवति। सूत्रार्थं कथयति व्याख्याता। वसनिवासे डुवपबीजसन्ताने यजदेवपूजादौ राजृदीप्तौ व्रजगतौ विशरणादौ हनहिंसागत्योः वाश्रुशब्दे वदव्यक्तायां वाचि ण्यन्तः व्रियवर्णे ण्यन्तः एभ्यः इन् प्रत्ययः इत्यर्थः।
इञ इति प्रत्ययः एतेभ्यः भवति इति भावः। एवं खलु। एकमेकं रूपं साधयामः। वस् इति अस्ति, वासि तदुक्तं वासिच्छेदनवस्तुनि वापिः। वस्तुनि यदनन्तरं पूर्णविरामः स्थापनीयः मूले, वापि इति पृथक् अस्ति। तर्हि वस् इति धातोः तत्र ङित् अस्ति, अतः अतोपधायः इत्यनेन उपधा वृद्धिः भवति। अतः वास इ वासि छेदनवस्तुनि, नाम येन छेदनं क्रियते तादृशवस्तुविशेषः वासिः इत्युच्यते। सम्यक्। ततः वापिः, वप्पि इति अस्ति खलु, वप् धातोः इ उपधा वृद्धौ वापिः। एतत् कृतिकारादत्तिनः इति ङीषि वापि इत्यपि भवति। सम्यक्। ततः यज् अस्ति, इ उपधा वृद्धौ याजिः, कोऽर्थः यष्टा। वापि इत्यस्य कोऽर्थः जलाशयविशेषः। एवं खलु। ततः राजिः, तत्र राजृदीप्तौ इत्यस्मात् राजिः प्रायः पङ्क्तिः इति अर्थः भवति। एवं कृतिकारादत्तिनः इति कुर्मः चेत् राजी इत्यपि भवति। सम्यक्। ततः अग्रे धातुः भवति व्रज। एवं खलु, व्रजगतौ तत्र व्राजिः, कोऽर्थः वातालिः इति, न वायुसमूहविशेषः वाजिः इत्युच्यते। ततः षद् धातोः सद् धात्वा शोपदेशः सः सद् इति भवति। इ उपधा वृद्धौ सादिः, कोऽर्थः सारथिः इति। ततः सदि हनि इत्यस्ति खलु अग्रिमः धातुः। तत्र कथयति मूले निघातिर्लोहघातिनी इति भवति। लौहस्य कर्तनं वा घातः वा क्रियते, तद् निघातिः इत्युच्यते। तर्हि नि उजरूर्वात् हन धातोः इ। एवं खलु। होहन्ते णन्नेषु इत्यनेन, नाम उपधा वृद्धौ भवति। होहन्ते णन्नेषु इत्यनेन हकारस्य कुत्वेन घकारः भवति। ततः हनस्थो चिण्णलोः इत्यनेन धातुर्नकारस्य तकारादेशः भवति। निघात् इ निघाति, विभक्तिकार्ये कृते निघातिः इति सिद्ध्यति। सम्यक्। अग्रे वाशिरग्निः, व्याख्याता कथयन्नस्ति तत्र वाशिरिति ञो ञित्वादुपधा वृद्धिः, शेषं स्पष्टम् अस्तु। एवं खलु। वाश्रशब्दे इति धातोः इन् भवति, वाशिः इति अग्निः इति भवति। अग्रे जले तु क्लीबं, वाशिरग्निः। अग्रे वादिर्विद्वान्, पूर्णविरामः स्थापनीयः तदनन्तरम्। एवं खलु। तत्र वद धातोः इ इति प्रत्ययः भवति, उपधा वृद्धिः। वादिः, कोऽर्थः विद्वान्। वारिर्गजबन्धनी इति। एवं खलु। तर्हि प्रकृते वृधातोः इ इति परतः अचोन्यणिति इत्यनेन वृद्धिः भवति। वार इ वारि। एवं खलु। अथवा न, एकक्षणं, मूले वारि इति। एवं खलु। वाशि वादि वारि इति ण्यन्तानां निर्देशः कृतः वर्तते। तथा चेत् वाशि इत्यपि ण्यन्तः एव ग्राह्यः। इञ इ सति णेरणिटि इत्यनेन णेः लोपः, वाशि इति भवति। वादि इत्यपि ण्यन्तः एव ग्राह्यः। पुनः वारि इत्यपि ण्यन्तः एव ग्राह्यः। णेरणिटि इत्यादिकं कृत्वा वार इ वारि इति रूपं भवति जलार्थे।
जले वारिर्गजबन्धनी इति अस्ति, पुल्लिङ्गे अपि अस्ति भोः। गजः बध्यते यया शृङ्खलया सा वारिः। जले तु क्लीबं, नपुंसकलिङ्गे तु वारिणी वारीणि इति इमानि रूपाणि भवन्ति इति अत्र स्पष्टतया अवगन्तव्यम्। अग्रे बाहुलकाद् वारिः पथिकसंहतौ इत्यपि उच्यते। पथिकार्थे संहत्येः अर्थे अथवा पथिकस्य संहत्यर्थे भवति इति उच्यते। अथवा पथिकश्च संहतश्च पथिकसंहतौ वारिः भवति इति। संहतः नाम समूहविशेषः। तदिदं बाहुलकात् सिद्ध्यति। अधुना अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते, नहो भश्च इति अस्ति। नहः इति पञ्चम्यन्तं भवति, भः इति प्रथमान्तं, च इति अव्ययपदं भवति। एवं खलु। तत्र एवं वसिवपि इत्यादि गतसूत्रात् इय इति अनुवर्तते। व्याख्याता कथयति सूत्रार्थम्। णः बन्धने अस्मात् इय स्यात् हकारस्य भकारश्च। तर्हि नः इ नभ इ ङित्वात् तत्र उपधावृद्धिः नाभ इ नाभि नाभिः कथयति। नाभिः स्यात् क्षत्रिये पुंसि। एवं खलु। क्षत्रियार्थे पुल्लिङ्गे अर्थे च भवति। प्राण्यङ्गे तु स्त्रियां भवति। पुंस्यपि इति केचित्, नाम प्राण्यङ्गे पुल्लिङ्गे अपि भवति इति केचन कथयन्ति इति भावः। अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते, कृषेर्वृद्धिश्छन्दसि इत्यस्ति। तत्र कृषेः इति पञ्चम्यन्तं भवति, वृद्धिः इति प्रथमान्तं भवति, छन्दसि इति सप्तम्यन्तं भवति। तत्र वसिवपि इत्यादि सूत्रात् इय इत्यनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्र। कृशविलेखने इत्यस्मात् वृद्धिश्च इत्यर्थः, नाम इयपि भवति वृद्धिरपि भवति। कार्षिरिति ऋकारस्य आर्वृद्धिः। लोके तु इगुपधात् किदित्यनेन इनि कृषिरेव इत्यर्थः। वेदे कार्षिः भवति, लोके तु कृषिः इति सिद्ध्यति इति भावः। अग्रे सूत्रं भवति, श्रः शकुनौ इति। सम्यक्। वसिवपि इत्यादि सूत्रात् इय इत्यनुवर्तते। व्याख्यात्रा सूत्रार्थोच्यते, श्रूहिंसायाम् अस्मात् शकुनौ वाच्ये। शकुनिः अर्थात् पक्षी। इय स्यात्। शारीरिति इयो ङित्वाद् वृद्धिः इति। नाम ङित् अस्ति, अतः कृत्वा श्रु इत्यत्र यः ऋवर्णः तस्य आ इति वृद्धिः रपरसती भवति। अतः तत्र शारिः इति सिद्ध्यते। एवं खलु। शारिका इत्यपि पक्षे इत्यपि मूले न सः तु अर्थः उच्यमानः अस्ति। शारिः अर्थात् शारिका नाम पक्षी, पक्षीविशेषः भवति खलु। शकुनौ अत एव उक्तं श्रः शकुनौ। अस्तु अग्रे सूत्रं भवति, कृञ उदीचाङ्कारुषु। तत्र कृञः इति पञ्चम्यन्तं भवति, उदीचाम् इति षष्ठ्यन्तं भवति, कारुषु इति सप्तमीविभक्ते बहुवचनान्तं भवति। सम्यक्। वसिवपि इत्यादि सूत्रात् इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति,
डुक्रियकरणे अस्मात् कारुषु अर्थात् शिल्पिषु वाच्येषु इञ स्यात्। कारु इति रूपं पूर्वं साधितं वा इति स्मरन्नस्मि। अस्तु, तर्हि कृ इञ अचोन्यणिति वृद्धिः। कार इ कारि विभक्तिकार्ये कृते कारिः को अर्थः? शिल्पि इति अर्थः। ततः अग्रे भवति सूत्रं जनिघसिभ्याम् इण् इति। जनिघसिभ्याम् इति पञ्चम्यन्तं भवति, इण् इति प्रथमान्तं भवति। निवृत्तः सूत्रार्थः उच्यते व्याख्यात्र। जनीप्रादुर्भावे घस्लु भक्षणे आभ्याम् इण् स्यात्। आभ्याम् इण् इति प्रत्ययः भवति। सम्यक्। ततः जन् इण् णित्वात् उपधः वृद्धिः। नैव, इण् इति प्रत्ययः एवमेव णित्नापेक्षितः खलु। सत्यं सत्यम्, उपधः वृद्धिः प्राप्यते परन्तु निषिध्यते। कुतः? तद्व्याख्यातः कृते जनिवध्योश्चेति निषेधः। कस्य? उपधः वृद्धेः निषेधः इति भावः। जनिः कोऽर्थः? जननम् इति अर्थः, जन्म वा। घसि एवं खलु। घासिर्भक्ष्यमग्निश्च, भक्ष्यं यस्य खादनं क्रियते तद् अपि च अग्निः इत्यपि अर्थः भवति। सम्यक्। इति अग्रे सूत्रं भवति अज्जतिभ्यां च इति। अज्जतिभ्याम् इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। गतसूत्रात् जनीघसीभ्याम् इत्यतः इण् इति च अनुवर्तते। सूत्रार्थः उच्यते अजगतिक्षेपणयोः अत सातत्यगमने आभ्याम् इण् स्यात्। आभ्याम् इण् इति प्रत्ययः भवति। सम्यक्। ततः रूपं साध्यते आजिः सङ्ग्रामः एवं खलु। अजधातो इण् उपधः वृद्धिः भवति। आजिः सङ्ग्रामः इत्यर्थः। आतिः पक्षी, अतधातोः इणि उपधः वृद्धिः भवति पक्षी। व्याख्यातः कृते आजिरिति इण्युपधः वृद्धिः। वीभावस्तु बाहुलकान्न अस्तु। समे क्ष्मांशे रणेऽप्याजिः इत्यमरः अस्तु। आदिशब्दस्तु उदाहृत एव। ततः अग्रे सूत्रं पादे च। पादे इति सप्तम्यन्तं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र अग्रे पाद इति सप्तमं, च इति एवं सूत्रं पठितं खलु। जनिघसीभ्याम् इण् इति। ततः इण् इति चापि अनुवर्तते। अतः सूत्रार्थं कथयति व्याख्यातः पादशब्दे उपपदे अज अत आभ्याम् इण् स्यात् इत्यर्थः। एवं खलु। पदाजिः कथयति पादस्य पदाज्यादिगोपहतेषु इति पदादेशः पूर्वं पठितः अस्माभिः सुष्ठुतया। अतः पादाजिः इति न भवति, पदाजिः। तर्हि पदा पद् अज इण उपधः वृद्धिः पद आज इ पदाजि इति सिद्ध्यति। एवं खलु। पद्भ्यां यः गमनं करोति सः पदाजिः इति उच्यते। एवमेव पदातिः, पद्भ्यां यः गच्छति। पद अत् इण उपधः वृद्धिः पदात् इ पदाति पदातिः इति च रूपं तत्र सिद्धं भवति इति एतावान् विशेषः येषु सूत्रेषु भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमपाठे उपस्थिताः भवामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रारहन्ति चणैर्पुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उणादिप्रकरणस्यास्य चतुर्थस्य पादस्य षष्ठ एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।